ध्यायामि दक्षिणगते ध्यायामि दक्षिणगते हरिवर्षवर्षे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्ध एकशुद्ध ज्ञानप्रदं नरहरिं ज्ञानप्रदं नरहरिं भगवन् भवन्तं भगवन् भवन्तं. Now again let us repeat. ध्यायामि दक्षिणगते ध्यायामि दक्षिणगते हरिवर्षवर्षे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्ध एकशुद्ध ज्ञानप्रदं नरहरिं ज्ञानप्रदं नरहरिं भगवन् भवन्तं भगवन् भवन्तं. Now let us sing line by line slowly. ध्यायामि दक्षिणगते हरिवर्षवर्षे ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्ध उत्तुङ्गशान्तधवलाकृतिम् एकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तं ज्ञानप्रदं नरहरिं भगवन् भवन्तं. Now again let us sing line by line slowly. ध्यायामि दक्षिणगते हरिवर्षवर्षे ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्ध उत्तुङ्गशान्तधवलाकृतिम् एकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तं ज्ञानप्रदं नरहरिं भगवन् भवन्तं. Now let us sing the full sloka slowly. ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्ध
ज्ञानप्रदं नरहरिं भगवन् भवन्तम्. Again, let us repeat the full sloka slowly. ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तम्. Now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तम्. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा. गुरुवायूरप्पा चरणम्.